त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यपाणवेशेनान्ये शिवाञ्जपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्मिञ्चराय द्विषीमते पतीनां पतये नमो नमो बभ्रसाय विद्यादिने पतये नमो नमो हरिकेशायोपवीदिने पुट्टानां पतये नमो नमो भवस्य हेते जगदां पतये नमो नमो रुद्राय तदाविने क्षेत्राणां पतये नमो नमः शूदाय हन्त्याय वनानां पतये नमो नमो रोहिताय स्तपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय रक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नमः धावते सद्वनां पतये नमः। नमः सगवाणाय नित्यादिनः व्याधिनीनां पतये नमो नमः गगवाय निषङ्गिने सेनानां पतये नमो नमो निषङ्गिने श्रीमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूणां पतये नमो नमो निचेरवे परिकरायारण्यानां पतये नमो नमः श्रीगाभिभ्यो जिगागुंसभ्यो मुट्टरां पतये नमो नमः शिवभ्यो नक्तञ्जरभ्यः प्रगन्तानां पतये नमो नमो वुट्नीशिने गिरिजराय कुलिञ्चानां पतये नमो नमः विषमभ्यो नभ्यश्च वो नमो नमः आजन्मानेभ्यः प्रयुदानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यभ्यश्च वो नमो नमः आसीनेभ्यः शयानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः स्त्रिष्टद्भ्यो गावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमः अश्वेभ्यश्च वो नमः नमः व्याधिनेभ्यो विविद्यन्तेभ्यश्च वो नमो नमः उगणाभ्यः श्रीवम्बरेभ्यश्च वो नमो नमः गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो प्राणेभ्यो प्राणपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महभ्यः शुचुरेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमः सेनाभ्यश्च वो नमो नमः क्षत्रुभ्यः संघेतृभ्यश्च वो नमो नमः स्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलारेभ्यः कर्मारेभ्यश्च वो नमो नमः कुञ्जितेभ्यो निधारेभ्यश्च वो नमो नमः गिरिभ्यो धन्वकृभ्यश्च वो नमो नमो मृगयुभ्यः स्वरिभ्यश्च वो नमो नमः स्वभ्यः स्वपदिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः सर्वाय च वशपतये च नमो नीलग्रीवाय च श्रीकण्ठाय च नमः कपर्दिने च युक्तकेताय च नमः सहस्राक्षाय च सतधन्वने च नमो गिरिताय च श्रीविष्टाय च नमो मेरुष्टमाय येषुपदे च नमो स्वाय च वामनाय च नमो प्रगते च वर्षीयते च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः मदवेदाजिराय नमः शीघ्र्याय च शीभ्याय च नमः ऊर्ध्याय च वसन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो यमाय च परगम्भाय च नमो जगन्याय च बुद्ध्याय च नमः सोभ्याय च रविसर्याय च नमो याम्याय च क्षेम्याय च नमो दुर्भर्याय च कल्याय च नमः सोग्याय च वसान्याय च नमो वन्याय च गक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशिषेणाय च आसुरताय च नमः शूराय च प्रविन्दते च नमो कर्मिणे च प्रोदिने च नमो बिल्विने च कवचिने च नमः श्रुताय च सुरसेनाय च नमो दुन्दुभ्याय च हरण्याय च नमो कृष्णवे च प्रभुषाय च नमो धूताय च प्रगिताय च नमो निषङ्गिने च श्रुतिमते च नमः श्रीकेशवे च युतिने च नमः स्वायुधाय च सुधर्मणे च नमः श्रुत्याय च पद्याय च नमः कात्याय च नीत्याय च नमः सूर्याय च दस्याय च नमो
याय च रेश्मियाय च नमो वास्तव्याय च वास्तुवाय च ओम नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः शंगाय वदसमये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हनीयते च नमो वृक्षेभ्यो हरिकेतेभ्यो नमस्काराय नमः शम्भवे च मयोभवे नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः स्थित्याय च कुल्याय च नमः पाद्याय च वाद्याय च नमः प्रदरणाय च उत्तरणाय च नमः आधार्याय च लाद्याय च नमः सत्याय च वेण्याय च नमः शिवत्याय च प्रभाग्याय च नमः हिरण्याय च प्रपद्याय च नमः किगंशिलाय च क्षयनाय च नमः कवर्तिने च युत्सये च नमो गोप्याय च कृत्याय च नमः स्कल्प्याय च गेट्याय च नमः काट्याय च करेट्याय च नमो हृदयाय च नेट्याय च नमः भागं सव्याय च दस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय च लप्याय च नमः ऊर्जाय च सूर्याय च नमः प्रज्ञाय च वर्णसत्याय च नमो भगरमाणाय च विघ्नदे च नमः आदिरदे च प्रकिरदे च नमो वज्रिकेभ्यो देवानागुं हृदयेभ्यो नमो विच्छिन्नकेभ्यो नमो विचिह्नकेभ्यो नमः निहतेभ्यो नमः नीलकेभ्यः रापे अन्धतत्पदे दरिद्रन्नीललोहिता येषां पुरुषाणां येषां वधूनां माहेर्मा रोमो येषां किञ्चनाममते राये रुद्रशिवा तनो शिवा विश्वाहवेडजे शिवा रुद्रस्य वेडजे जनानो मृणजीवते इमागं रुद्राय नवते कवर्तिने क्षयद्वीराय प्रभरामहे मतिम् यदा न समदद्दिपदे चतुष्पदे विश्वं मुरुटन् ग्रामे अस्मिन्ननादुरम् मृडालो रुद्रो मयस्कृते क्षयद्वीराय नमसाविते मते यच्छञ्जयोश्च मणुरायते पिता तदस्य मदवरुद्रप्रणीतो मानो महान्तमुदमानो अर्धकं मानवुक्षन्दमुदमानवुक्षितम् मानो मदे पितरं मोदमादरं प्रियामानस्तनवो रुद्ररीरिषः मानस्तोगे नरये मानायुरिमानो गोषुमानो अश्वेधुरीरिषः वीरान्मानो रुद्रभाविदो मदे अहिष्मन्दो नमदाविदे मदे आनात्ते गोग्न उदपूरुषन्ने क्षयद्वीराय सुम्नमस्मे ते अस्तो रक्षाजनो हरिदेव भ्रूगिराय सर्वयच्छन्ति बर्हा युवानं मृगन्नभेवमुपात्तमुग्रम् मृडाजनिद्रे रुद्रस्तवानो अन्यन्ते अस्मन्निव बन्धुसेनाः हरिणो रुद्रस्य हेदुर्वृणक्तमरिद्देशस्य दुर्मदिरघायो अवस्थिरामगमध्यस्तनुष्वमीण्डस्तो गायतनयाय मृडया ेडन्तमशिवो नः सुमना भव परमे वृक्षाय धन्यदाय कृत्यन्वदानाचरविनागम्बे प्रदागहे विगिरिधविलोहित नमस्ते अस्तु भगवान् यास्ते सहस्रगं ये देहोऽन्यमस्मन्निव बन्धुताः सहस्राणि सहस्रदा भगवो तव एतयः तासावीशानो भगवत्पराधीनामुखाकृते सहस्राणि सहस्रदो ये रुद्राधिभूम्या एतदागं सहस्रयो जने वदन्वानि जन्मदे अस्मिन् महर्तन्नवेन्दरिङ्गे भवादि नीलग्रीवास्ति दिगन्ता सर्वादः क्षमजनाः नीलग्रीवास्ति दिगन्तादिवं रुद्रावुपस्थिताः ये वृक्षेषु सस्मिञ्जरा नीलग्रीवाविलोहिताः ये भूतानामिधिपतयो विशिखादक्कवर्तिनः ये अन्येषु विविच्यन्ते वात्रेषु विपदो जनाने ये पदा
प्रजनन्ते श्रीगावन्तो निषङ्गिनः ये रामन्दशौयागं दशदिनो रुद्राविदत्तिरे वेदागं सहस्रयोजने वदन्मा विदन्मसे नमो रुद्रेभ्यो ये पृथिव्या ये अन्तरिक्षे रामन्नं वातो वर्षविधमस्तेभ्यो नः प्राचेदत दक्षिणा नः प्रतीचेदतोऽधि चेदतोद्वास्तेभ्यो नमस्ते नो मृणयन्ति ते यन्विष्णो यश्चरोद्येतिदं भोजं भेदधामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् ऊर्वारुकमिव वन्दनां मृत्योर्मुक्तियमामृताने यो रुद्रो हतो यो अप्सयवोढति यो रुद्रो विश्वाभुवना विवेदस्मै रुद्राय नमोऽस्तु नमोऽग्निर्यस्सुधन्वायो विश्वस्य प्रगतिवेदस्य यज्वाः